भगवान की जय। प्यारे कृष्ण कन्हैया लाल की जय। ओम श्री राधा कृष्णाभ्याम नमः। ओम नमो भगवते वासुदेवाय। सुखदेव जी महाराज की जय। श्री व्यास जी महाराज की जय। श्रीमद्भागवते प्रथम स्कंधे अथ सप्तदशो अध्यायः। सूत उवाच। तत्र गोमिथुनं राजा हन्यमानमनाथवत् दण्डहस्तं च वृषलं ददृशे नृपलाञ्छनं वृषं मृडालधवलं मेहन्तमिव बिभ्यतं वेपमानं पदैकेन शीदन्तं सुद्रताडितं गां च धर्मदुघां दीनां भृशं शूद्रपदाहतां विवत्सां साश्रुवदनां क्षामां यवशमिच्छति पप्रच्छ रथमारूढः कार्तस्वरपरिच्छदं मेघगम्भीरया वाचा समारोपितकार्मुकः कस्त्वं मच्चरणे लोके बलाढ्यंस बलान् बली नरदेवोऽसि वेषेण नटवत्कर्मणा द्विजः यस्त्वं कृष्णे गते दूरं सह गाण्डीव धन्वना शोच्योऽस्य शोच्यान् रहसि प्रहरन् बधमर्हसि त्वां वा मृडालधवलः पादैर्न्यूनः पदाचरन् वृषरूपेण किं कश्चिद् देवो नः परिखेदयन् न जातु पौरवेन्द्राणां दोर्दण्डपरिरम्भिते भूतलेऽनुपतन्त्यस्मिन् विना ते प्राणिनां शुचः मा सौरभेयानुशुचे व्योतु ते वृषलादभयं मा रोदीरम्भभद्रं ते खलानां मयि शास्तरि यस्य राष्ट्रे प्रजाः सर्वास्त्रस्यन्ते साधुव्यसाधुभिः तस्य मत्तस्य नश्यन्ति कीर्तिरायुर्भगो गतिः एष राज्ञां परो धर्मो ह्यार्तानामार्तिनिग्रहः अतेनं वधिष्यामि भूतद्रोहं सत्तमं को वृश्चत तौ पादांश त्रीन् सौरभेय चतुष्पदे मां भुवंस्त्वादृशा राष्ट्रे राज्ञां कृष्णानुवर्तिनाम् आख्याहि वृषभद्रं वः साधूनां कृतागशाम् आत्मवैरूप्यकर्तारं पार्थानां कीर्तिदूषणम् जनेनागस्य घं युञ्जन् सर्वतोस्य च मद्भयं साधूनां भद्रमेव स्याद् साधुदमने कृते अनागस्विः भूतेषु य आगस्कृन्निरङ्कुशः आहर्तास्मि भुजं साक्षात् अमर्तस्यापि सङ्गदं राज्ञो हि परमो धर्मः स्वधर्मास्थानुपालनं शासतोऽन्यान् यथा शास्त्रम् अनापद्युत्पथानिः धर्म उवाच। एतद्वः पाण्डवेयानां युक्तमार्ताभयं वचः येषां गुणगणैः कृष्णो दौत्यादौ भगवान् कृत न वयं क्लेशबीजानि यतः स्युः पुरुषर्षभ पुरुषं तं विजानीमो वाक्यभेदविमोहिताः केचिद् विकल्पवसना आहुरात्मानम् आत्मनः दैवमन्ये परे कर्म स्वभावं परे प्रभुम् अप्रतर्क्यादि निर्देशयादिति केष्वपि निश्चयः
अत्रानुरूपं राजर्षे विमृश स्वमनीषया। सूत उवाच एवं धर्मे प्रवदति स सम्राट् द्विजसत्तमः समाहितेन मनसा विखेदः पर्यचष्टतं। राजोवाच धर्मं ब्रवीषि धर्मज्ञे धर्मो असि वृषरूपधृक् यद् धर्मकृतः स्थानं सूचकस्यापि तद्भवेत् अथवा देवमायाया नूनं गतिर्गोचरा चेतसो वचश्चापि भूतानामिति निश्चयः तपः शौचं दया सत्यम् इति पादाः कृते कृताः अधर्माशस्त्रयो भग्नाः ईश्मयसङ्गं दैस्तौ इदानीं धर्मपादस्ते सत्यं निर्वर्तयेद्यतः तं जिघ्रक्षत्यधर्मो अयम् अनृतेनैधितः कलिः इयं चाभूर्भगवता न्यासितोरुभरा सती श्रीमद्धिस्तत्पदन्यासैः सर्वतः कृतकौतुका सोचत्यश्रुकला साध्वी दुर्भगे बोझिताधुना अब्रह्मण्या नृपव्याजाः शूद्रा भोक्ष्यन्ति मामिति इति धर्मं महीं चैव सान्त्वयित्वा महारथः निशातमा ददे खड्गं कलये धर्महेतवे तं जिघांसुम् अभिप्रेत्य विहाय नृपलाञ्छनं तत्पादमूलं शिरसा समगाद्भयविह्वलः पतितं पादयोर्वीरः कृपया दीनवत्सलः शरण्यो नावधीच्छलोक्ये आह चेदं हसन्निव। राजोवाच नाते गुणाकेशयशोधराणां बद्धाञ्जलेर्वै भयमस्ति किञ्चित् न वर्तितव्यं भवता कथञ्चन क्षेत्रे मदीये त्वं धर्मबन्धुः त्वां वर्तमानं नरदेवदेहेश वनुप्रवृत्तोऽयं धर्मपूगः लोभोनृतं चौर्यमनार्यम् अहो ज्येष्ठा च माया कलहश्च दम्भः न वर्तितव्यं तद्धर्मबन्धो धर्मेण सत्येन च वर्तितव्ये ब्रह्मावर्ते यत्र यजन्ति यज्ञैर्यज्ञेश्वरं यज्ञवितान् वेद्यः यस्मिन् हरिर्भगवान् इज्यमान इज्यामूर्तिर्यजतां समतनोति कामान् मोघान् स्थिरजङ्गमानाम् अन्तर्बहिर्वायुरिवैष आत्मा। सूतोवाच परीक्षितैव मादिष्टः सकलिर्जातवेपथुः तमुद्यताशिमाहेदं दण्डपाणिमिवोद्यतं। कलिरुवाच यत्र क्वचन वक्ष्यामि सार्वभौम तवाज्ञया लक्ष्ये तत्र तत्रापि त्वामात्तेषु सरासनं तन्मे धर्मभृतां श्रेष्ठ स्थानं निर्देष्टुमर्हसि यत्रैव नियतो वत्स्य आतिष्ठन्स्तेऽनुशासनं। सूतोवाच अभ्यर्थितस्तदा तस्मै स्थानानि कलये ददौ द्यूतं पानं स्त्रियः सूना यत्राधर्मश्चतुर्विधः पुनश्चायाचुमानाय जातरूपं दात्प्रभुः ततो नृतं मदं कामं रजो वैरं च पञ्चमम् अमूनि पञ्च स्थानानि यधर्मप्रभवः कलिः औत्तरेयेण दत्तानि न्यवशत्तन्निदेशकृत् अथैतानि न सेवेत बभूषुः पुरुषः क्वचित् विशेषतो धर्मशीलो राजा लोकपतिर्गुरुः वृषस्य नष्टान् स्त्रीन् पादान् तपः शौचं दयामिति प्रतिसन्दध आश्वास्य महीं चासमवर्धयत्
स एष एतर्ह्यध्यास्त आसनं पार्थिवोचितं पितामहेनोपन्यस्तं राज्ञारण्यं विवीक्षता आस्ते अधुना स राजर्षिः कौरवेन्द्रश्रियोल्लसन् गजाह्वे महाभागश्चक्रवर्ती बृहच्छ्रवाः इत्थं भूतानुभावोऽयम् अभिमन्युसुतो नृपः यस्य पालयतः क्षोणीं यूयं सत्राय दीक्षिताः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथम स्कन्धे कलिनिग्रहो नाम सप्तदशोऽध्यायः। बोलो वृंदावन बिहारी लाल की जय। अथ अष्टादशोऽध्यायः। सूत उवाच यो वै द्रोण्यस्त्रविप्लुष्टो न मातुरुदरे मृतः अनुग्रहाद् भगवतः कृष्णस्याद्भुतकर्मणः ब्रह्मकोपोत्थिताद्यस्तु तक्षकात् प्राणविप्लवात् न सम्मुमोहोरुभयात् भगवत्यर्पिताशयः उत्सृज्य सर्वतः सङ्गं विज्ञाता जितसंस्थितिः वैयासिकैर्जहौ शिष्यो गङ्गायां स्वं कलेवरं नोत्तमश्लोकवार्तानां जुषेतां तत्कथामृतं स्यात् सम्भ्रमोऽन्तकालेऽपि स्मरतां तत्पदाम्बुजं तावत् कलिर्न प्रभवेत् प्रविष्टोऽपि सर्वतः यावदीशो महानुर्व्यामाभिमन्यव एकराट् यस्मिन् हनिर्हेव भगवानुत्ससर्जगां तदैवेहानुव्रतो असावधर्मप्रभवः कलिः नानुद्वेष्टि कलिं सम्राट् सारङ्ग इव शार्भुक कुशलान्यासु सिद्धयन्ति नेत्राणि कृतानि यत् किं नु बालेषु सूरेण कलिना धीरभीरुणा अप्रमत्तः प्रमत्तेषु यो व्रको नृषु वर्तते उपवर्णितमेतद्वः पुण्यं पारीक्षितं मया वासुदेव कथोपेतम् आख्यानं यद् पृच्छत् याः कथा भागवतः कथनीयोरुकर्मणः याः कथा भगवतः कथनीयोरुकर्मणः गुणकर्माश्रयाः पुंभिः संसेव्यास्ता बुभुषुभिः। ऋषयः ऊचु सूतजीवसमाः सौम्ये शाश्वतीर्विशदं यशः यस्त्वं शंससि कृष्णस्य मर्त्यानाममृतं हि नः कर्मण्यस्मिन्नाश्वासे धूम्रात्मनां भवान् अपाययति गोविन्द पादपद्मासवं मधु तुलयां लवेनापि न स्वर्गं न पुनर्भवं भगवत्सङ्गीसङ्गस्य मर्त्यानां किमुताशिषः को नाम तृप्येद रसवित्कथायां महत्तमैकान्तपरायणस्य नान्तं गुणानां गुणस्य जगमुर्योगेश्वरा ये भवपाद्ममुख्याः तन्नो भवान् वै भगवत्प्रधानो महत्तमैकान्तपरायणस्य हरेरुदारं चरितं विशुद्धं शुश्रूषतां नो वितनोति विद्वन् स वै महाभागवतः परीक्षित येनापवर्गाख्यमदभ्रबुद्धिः ज्ञानेन वैयासिकशब्दितेन भेजे खगेन्द्र ध्वजपादमूलं तन्नः परं पुण्यं संव्रतार्थम् आख्यानमत्यद्भुतयोगनिष्ठम् आख्याह्यनन्ताचरितोपपन्नं पारीक्षितं भागवताभिरामम्। सूत उवाच अहो वयं जन्मभृतोऽध्यहास्म वृद्धानुवृत्त्यापि विलोम जाताः
दौष्कुल्यमाधिं विध्नोति शीघ्रं महात्मानां कृतः पुनर्गृणतो नाम तस्य महात्मैकान्तपरायणस्य योऽनन्तशक्तिर्भगवाननन्तो महद्गुणत्वादयमनन्तमाहुः एतावतालं ननु सूचितेन गुणैरसाम्यानतिसायनस्य हित्वेतरान् प्रार्थयतो विभूतिर्यस्याङ्घ्रिरेणुं जुषतेन भीप्सोः अथापि यत्पादनखावसृष्टं जगद्भिरिञ्चोपहृतार्हणाम्भः शेषं पुनात्यन्त्यतमो मुकुन्दात् को नाम लोके भगवत्पदार्थः यत्रानुरक्ताः सहसैव धीरा व्यपोह्य देहादिषु सङ्गमूढं व्रजन्ति तत्पारमहंस्यमन्त्यं यस्मिन् हिंसोपशमः स्वधर्मः अहं हि पृष्टो अर्यमणो भवद्भिः आचक्ष आत्मावगमोऽत्र यावन् नभः पतन्त्यात्मशमं पतत्रिणः तथा समं विष्णुगतिं विपश्चितः एकदा धनुरुद्यम्ये विचरन् मृगयां वने मृगाननुगतः श्रान्तः क्षुधितस्त्रशितो भृशं जलाशयं चक्षाणः प्रविवेश तमाश्रमं ददर्श मुनिमासीनं शान्तं मीलितलोचनं प्रतिरुद्धेन्द्रियप्राणमनो बुद्धिम् उपारतं स्थानत्रयात् परं प्राप्तं ब्रह्मभूतं विक्रियं विप्रकीर्णजटाच्छन्नं रौरवेणाजिनेन च विशुष्यत्तालुरुदकं तथा भूतमयाचत अलब्धतृणभूम्यादिर्सम्प्राप्तार्घ्यशून्यतः अवज्ञातमिवात्मानं मन्यमानश्चुकोपः अभूतपूर्वः सहसा क्षुत्रडभ्यामर्दितात्मनः ब्राह्मणं प्रत्यभूद्ब्रह्मन् मत्सरो मन्युरेव च स तु ब्रह्मऋषेरंसे गतासु मुर्गं रुषा विनिर्गच्छन् धनुष्कोट्या निधाय पुरमागमत् एष किं निभृताशेष कर्णो मीलिते क्षणाः मृषा समाधिराहोस्त्व किं नु स्यात् क्षत्रबन्धुभिः तस्य पुत्रोऽति तेजस्वी विहिरन् बालकोर्भकैः राज्ञाघं प्रापितं तातं श्रुत्वा तत्रेदम् अब्रवीत् अहो अधर्मः पालानां पीन्वां बलिभुजामिव स्वामिन्यघं यद् दासानां द्वारपानां सूनामिव ब्राह्मणैः क्षत्रबन्धुर्हि द्वारपालो निरूपितः स कथं तद्गृहे द्वास्थः सभाण्डं भोक्तुमर्हति कृष्णे गते भगवति शास्त्रयुत्पथगामिनां तद्भिन्न सेतूनध्याहं शास्मि पश्यत मे बलम् इति उक्त्वा रोषताम्राक्षो वयस्यान्रसिबालकः कौशिक्याप उपस्पृश्य वाग्वज्रं विससर्जः इति लुण्ठितमर्यादं तक्षकः सप्तमेहनि दक्ष्यति स्म कुलाङ्गारं चोदितो मे तदद्रुहं ततो भेत्याश्रमं बालो गले सर्पकलेवरं पितरं वीक्ष्य दुःखार्तो मुक्तकण्ठो रुरोदः
सावो आङ्गिरसो ब्रह्मन् श्रुत्वा सुतविलापनम् उन्मील्य शनकैर्नेत्रे दृष्ट्वा स्वांसे मृतोरगं विसृज्य पुत्रं प्रपच्छ वत्स कस्माद्धिरोदिसि केन वा ते अपकृतम् इति युक्तः स न्यवेदयत्। निशम्य सप्तं तदर्हं नरेन्द्रं स ब्राह्मणो नात्मजमभ्यनन्दत् अहो वतान्हो महदज्ञ ते कृत मल्पीयसि द्रोह उरुर्दमो धृतः न वै नभिर्नरदेवं पराख्यं सम्मातुमर्हस्य विपक्वबुद्धे यत्तेजसा दुर्विषहेण गुप्ता विन्दन्ति भद्राण्य कुतो भयाः प्रजाः अलक्ष्यमाणे नरदेव नाम्ने रथाङ्गपाणा वै मङ्गलोकाः तदा हि चौरप्रचुरो विनङ्क्ष्य त्यरक्ष्यमाणो विवरूथवत् क्षणात् तदद्य नः पापमुपैत्यनन्वयं यन्नष्टनाथस्य वशोर्विलुम्पकात् परस्परं घ्नन्ति सपन्ति व्रजते पशून् स्त्रियोऽर्थान् पुरुदस्य वो जनाः तदार्यधर्मश्च विलीयते नृणां वर्णाश्रमाचारे युतस्त्रयीमयः ततोऽर्थकामाभिनिवेशितात्मनां सूनां कपीनामिव वर्णशङ्करः धर्मपालो नरपतिः स तु सम्राट् बृहच्छ्रवा साक्षान्महाभागवतो राजर्षि हयमेधयाट् क्षुत्रट्श्रमयुतो दीनो नैवाश्मच्छापमर्हति अपापेषु स्वभृत्येषु बालेनापक्वबुद्धिना पापं कृतं तद्भगवान् सर्वात्मा क्षन्तुमर्हति तिरस्कृता विप्रलब्धाः सप्ताह क्षिप्ता हता अपि नास्य तत्प्रतिकुर्वन्ति तद्भक्ताः प्रभवोऽपिः इति पुत्रकृताघेन सोऽनुतप्तो महामुनिः स्वयं विप्रकृतो राज्ञा नैवाघं तद्चिन्तयत् प्रायशः साधवो लोके परैर्द्वन्द्वेषु योजिताः न व्यथन्ति न हृष्यन्ति यत् आत्मा गुणाश्रयः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथम स्कन्धे विप्रशाप उपलम्भनम नाम 18 अध्यायः। बोलो वृंदावन बिहारी लाल की जय। अथ 19 अध्यायः। श्रुत उवाच महीपतिस्त्वत् तत्कर्मगर्ह्यं विचिन्तयन्नाम कृतं सुदुर्मनाः अहो मया नीचमनार्यवत्कृतं निरागसि ब्रह्मणि गूढतेजसि ध्रुवं ततो मे कृतदेवहेलनाद दुरत्ययं व्यसनं नातिदीर्घात् तदस्तु कामं त्वघ निष्कृताय मे यथा न कुर्यां पुनरेव मद्धा अद्यैव राज्यं बलमृद्धकोशं प्रकोपित ब्रह्मकुलानलो मे दहत्वभद्रस्य पुनर्न मे भूत् पापीयसि धीर द्विजदेव गोभ्यः सचिन्तयन्नित्थमथा शृणोद यथा मुनेः सुतोक्तो निरतिस्ततक्षकाख्यः ससाधु मेनेन चिरेण तक्षका नलं प्रसक्तस्य विरक्तिकारणम् अथो विहायेम ममुं च लोकं विमर्शितौ हेयतया पुरस्तात् कृष्णाङ्घ्रिसेवामधिमन्यमान उपाविशत् प्रायं मर्त्यनद्याम् या वै लसच्छीलतुलसीवमिश्र कृष्णाङ्घ्रिरेण्ड्व अभ्यधिकाम्बुनेत्री पुनातु लोकानुभयत्रशेषान् कस्तां न सेवेतुमरेष्यमाणः इति व्यवच्छिद्य स पाण्डवेयः प्रायोपवेशं प्रति विष्णुपद्यां
दध्यौ मुकुन्दाङ्घ्रिमनन्यभावो मुनिव्रतो मुक्तसमस्तसङ्गः तत्रोपजगमुर्भुवनं पुनाना महानुभावा मुनयः सशिष्याः प्रायेण तीर्थाभिगमापि देशैः स्वयं हि तीर्थानि पुनन्ति सन्तः अत्रिर्वसिष्ठश्च वनः शरद्वान् अरिष्टनेमिर्भृगुरङ्गिराश्च पराशरो गाधिसुतोऽथ राम उतत्थे इन्द्रप्रमदेध्मबाहौ मेघातिथिर्देवलाष्टिशेणो भारद्वाजो गौतमः पिप्पलादः मैत्रेय और्वाः कवशा कुम्भयोनिर्द्वैपायनो भगवान्नारदाश्च अन्ये च देवर्षि ब्रह्मर्षिवर्या राजर्षिवर्या अरुणादयश्च नानार्षेये प्रवरान् समेता नभ्यर्च्य राजा शिरसा भवन्दे सुखोपविष्टेष्वथ तेषु भूयः कृतप्रणामः स्वचिकीर्षितं यत् विज्ञापयामास विविक्तचेता उपस्थितोऽग्रेभिः गृहीतपाणिः। राजोवाच अहो वयं धन्यतमा नृपाणां महात्मानुग्रहणीयशीलाः राज्ञां कुलं ब्राह्मणपादशौचाद् दूराद् विशिष्टं बत कर्म तस्यैव मेघस्य परावरेषु व्यासक्तचित्तस्य ग्रहेषु भीक्षणं निर्वेदमूलो द्विजशापरूपो यत्र प्रसक्तो भयमासु धत्ते तमोपयातं प्रतियन्तु विप्रा गंगा च देवी धृतचित्तमीशे द्विजोपसृष्टः कुहकस्तक्षको वा दशत्वलं गायत विष्णुगाथाः पुनश्च भूयाद् भगवत्यनन्ते रतिः प्रसङ्गश्च तदाश्रयेषु महत्सु यामुपायामि सृष्टिं मैत्र्यस्तु सर्वत्र नमो द्विजेभ्यः इति स्मराजाध्यवसाय युक्तः प्राचीनमूलेषु कुशेषु धीरः उदङ्मुखो दक्षिणकूल आस्ते समुद्रपत्न्याः स्वसुतन्यस्तभाराः एवं च तस्मिन् नरदेवदेवे पायोपविष्टे दिविदेवसङ्घाः प्रशस्य भूमौ व्यकिरन् प्रसूनैर्मुदा मुहुर्दुन्दुभयश्च नेदुः महर्षयो वै समुपागताये प्रशस्य साध्वित्ये अनुमोदमानाः ऊचुः प्रजानुग्रहशीलसारा यदुत्तमश्लोकगुणाभिरूपं न वा इदं राजर्षिवर्यचित्रं भवत्सु कृष्णं समनुव्रतेषु येध्यासनं राजकिरीटजुष्टं सद्यो जहुर्भगवत्पार्श्वकामाः सर्वे वयं तावदिहास्महे अद्य कलेवरं यावद् असौ विहाय लोकं परं विरजस्कं विशोकं यास्यत्ययं भागवत प्रधानः आश्रित्य तदर्षिगणवचः परीक्षितः समं मधुच्युद्गुरुचाव्यलीकम् आभासतैनानभिनन्द्य युक्तान् शुश्रूमाणश्चरितानि विष्णोः समागताः सर्वत एव सर्वे वेदा यथा मूर्तिधरास्त्रिपृष्ठे नेहाथवामुत्र चाकश्चनार्थं ऋते परानुग्रहमात्मशीलं ततश्च वः प्रत्ययमिमं विप्रक्षे विश्रभ्य विप्रा इति कृत्यतायां सर्वात्मनां म्रियमाणश्च कृत्यं शुद्धं च तत्रामृताभियुक्ताः तत्राभवद्भगवान् व्यासपुत्रो यदृच्छयागामट्मानोऽनपेक्षः अलक्ष्यलिङ्गो निजलाभतुष्टो व्रतश्च बालैर्वधूतवेषाः।
तं दृष्ट्य वर्षं सुकुमारपादकरोरुबाह्वंसकपोलगात्रं चार्वायताक्षोन्नसतुल्यकर्ण शुभ्रवाननं कम्बुसुजातकण्ठं निगूढजत्रुं प्रथुतुङ्गवक्षसमावर्तनाभिं बलिबल्गूदरं च दिगम्बरं वक्त्रविकीर्णकेशं प्रलम्बबाहुं स्वमरोत्तमाभं श्यामं सदापि च वयोङ्गलक्ष्म्या स्त्रीणां मनोज्ञं रुचिरस्मितेन प्रत्युत्थितास्ते मुनयः श्वासनेभ्यः तल्लक्षणज्ञा अपि गूढवर्चसं विष्णुरातोत्थित आगताय तस्मै सपर्यां शिरसा जहार ततो निवृत्ता ह्यबुधाः स्त्रियोर्भका महासने सोपविवेश पूजितः ससंवृतस्तत्र महान् महीयसां ब्रह्मर्षि राजर्षि देवर्षि संघैः व्यरोचतालं भगवान् यथेन्दुर्ग्रहक्षतारानिकरैः परितः प्रशान्तमासीनं कुण्ठमेधसं मुनिं नृपो भागवतोऽभ्युपेत्य प्रणम्य मूर्धान्वहितः कृताञ्जलिर्नत्वा गिरासु नृत्यान्वपृच्छत्। परीक्षित उवाच अहो अद्य वयं ब्रह्मन् सतसेव्याः छत्रबन्धवः कृपयातिथिरूपेण भवद्भिस्तीर्थकाः कृताः येषां संस्मरणात् पुंसां सद्यः शुध्यन्ति वै ग्रहाः किं पुनर्दर्शनस्पर्श पादशौचासनादिभिः सान्निध्यात्ते महायोगिन् पातकानि महान्त्यपि सद्यो नश्यन्ति वै पुंसां विष्णोरिव सुरेतराः अपि मे भगवान् प्रीतः कृष्णः पाण्डुसुतप्रियः पैत्रस्यसेय प्रीत्यर्थं तद्गोत्रस्यात् बान्धवः अन्यथा ते व्यक्तगतेर्दर्शनं नः कथं नृणां नितरां म्रियमाणानां संसिद्धस्य वनीयसः अतः पृच्छामि संसिद्धिं योगिनां परमं गुरुं पुरुषस्येह यत् कार्यं म्रियमाणस्य सर्वथा यच्छ्रोतव्यमथो जप्यं यत् कर्तव्यं नृभिः प्रभो स्मर्तव्यं भजनीयं वा ब्रूहि यद्वा विपर्ययं नूनं भगवतो ब्रह्मन् ग्रहेषु ग्रहमेधिनां न लक्ष्यते ह्यवस्थानम् अपि गोदोहनं क्वचित्। श्रुतवाच एवमाभासितः पृष्टः स राज्ञा श्लक्षणया गिरा प्रत्यभाषत धर्मज्ञो भगवान् बादरायणिः इति श्रीमद्भागवते महापुराणे वैयासिक्याम् अष्टादशसहस्रयां पारमहंस्यां संहितायां प्रथमस्कन्धे शुक आगमनं नाम 19 अध्यायः इति प्रथमः स्कन्धः सम्पूर्णम्। हरि ओं तत्सत्। त्वदीयं वस्तु गोविन्दं तुभ्यमेव समर्पितम्।